रुद्राष्टाध्यायी चतुर्थोऽध्यायः। हरि ओं अभिभ्राड बृहत्पिबतु सौम्यं मध्वायुर्ददद्यज्ञपतावभिहृतं वातजुतोजो अभिरक्षति मना प्रजाः पुपोकपुरुधा विराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यं मजेन पावकचक्षसा भुरन्यन्तञ्जनानुत्पं वरुण पश्यसि देव्या वध्वर्जुवागतगुं रथेरसुर्जत्पचा मध्वाजज्ञगुं समञ्जाते तं प्रत्नतायं वेनश्चित्रं देवानां तं प्रज्ञता पूर्वता विश्वते मता ज्येष्ठता तिम्बर्हिकदगुं स्वर्विदं प्रतीचीनं मृजनन्दो हसे ध्वनिमाशुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोदयत्पृश्निगर्भा ज्योतिर्जरायुरजसो विमाने मम पागुं सङ्गमे सूर्यस्य शिशुन्व विप्रामतिभिर्हन्ति चित्रं देवानामुद्गादलिकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्तस्तु कश्च आनैडाभिर्विदते सुषस्ति विश्वानरः सविता देवयेतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिभित्वे मनिका ददद्यकच्चरुत्रहन्नूदगाभि सूर्य सर्वं तन्दिन्द्रते वशे तरणिर्विश्वदर्शतो ज्योतिष्कृतसि सूर्यविश्वमाभासि रोचनं तत्सूर्यस्य देवत्वं तन्महित्वमध्याकर्तोर्विततगु सञ्जभारजदेदयुक्तहरितः सदस्तादादद्रात्रिवासस्तनुते सिमस्मै तन्मित्रस्य वरुणस्यापि चक्षे सूर्यो रूपं गृणतेद्युरूपस्ते अनन्तमन्यददृशस्य पाजा कृष्णमन्यधरिता संवरन्ति वन्महा असि सूर्यबडादित्यमहा असि महस्ते सतो महिमापनस्य ते धा देवमहा असि वटसूर्यश्रवसा महा असि सत्रादेव महा असि मह्ना देवानां सूर्यः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्तैव सूर्यं विश्वेतीन्द्रस्य भक्षतो वसुनि जाते जनमानो ओजसा प्रतिभागन्नदितिम् अद्या देवा उदिता सूर्यस्य निरगुंहसः पिप्रता निरवद्यात् तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् इति रुद्रपाठे चतुर्थोऽध्यायः समाप्तम्।